वासमाना भुजङ्गैः कण्ठे कालाकपर्दा कलितशशिकला चण्डकोदण्डहस्ताः रक्षा रुद्राक्षमाला सुललितपुवपुषा शाम्भवा मूर्तिवेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् संच मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनश्च मे भद्रञ्च मे श्रेयस्य मे वस्यस्य मे यशस्य मे भगस्य मे द्रविणञ्च मे एन्ता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूच्य मे प्रसूच्य मे शीलञ्च मे लयञ्च मरुतञ्च मे अमृतञ्च मे यक्ष्मयञ्च मे नामयञ्च मे जीवातुच्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे अभयञ्च मे सुगञ्च मे शयनञ्च मे सूता च मे सुदिनञ्च मे ओम शांति शांति शांति। ఇప్పుడు శివునికి అభిషేకం చేస్తున్నట్టు ఇంకా వాటర్ తోటి చేస్తూ నేను 7 అనువాకాలు అయినాక అప్పుడు కొబ్బరికాయ కొట్టమంటే కొబ్బరికాయ నీళ్ళతో చేయి. అప్పటిదాకా వాటర్ తోటి నీ ఇష్టం పంచామృత ఇదేంటంటే దాంతో చేయి. ఓం నమో భగవతే రుద్రాయ. ఓం నమ్ ఇప్పుడు రుద్రం స్టార్ట్. ఓం నమస్తే రుద్రమన్యవ ఉతోతైషవే నమః. నమస్తే అస్తు ధన్వనే బాహువ్యాం తతే నమః. యాతైషు శివతమా శివం బభూవతే ధనుః. శివా శరవ్యాయా తవ తయానో రుద్రమృడయా యాతే రుద్రతను శివా తనూరఘోరా పాపకాశిని తయా నస్తనువాశంతమయా గిరిశంతా విచాకసీః. యామిషుం గిరిశంతహస్తే వివర్షస్తవే శివాం గిరిత్రతాం కురు మాహిదం శ్రీ పురుషం జగత్. शिवेन वचसा त्वा गिरिशा चावदामसि यदा न सर्वमिज्जगद् यक्ष्मगुं सुमना असत्. अद्य बोधति वक्ता प्रथमो दैव्यो विशक्. ऐगस्त सर्वान् जम्बयन् सर्वान् जयातु धान्यः. असौ यो ताम्रो अरुणमुत बभ्रुः सुमङ्गलः. एचेमागुं रुद्रावितो दिक्षु स्थिता सहस्रशो वैशाखं येन धीमहि. असौ यो वसर्पति नीलग्रीवो विलोहितः. उतैनं गोपादृशन्नदृशन्नुदहार्यः. उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे. अतो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः. प्रमुञ्चदन्वनस्तमुभयो याग्नियोर्जां याचते अस्तैषवः परातावगवो वप. अवतत्वदनुस्वगुं सहस्राक्षशतेषु दे. निशीर्य शल्यानामुका शिवो न सुमना भव. विज्जं धनुकपर्दिनो विशल्यो वानवागं उत. अनेशन्नस्तेषवाहुरस्य निषङ्गतिः. याते हेतिरीडुस्तमहस्ते बभूवते धनुः. तयास्मान् विश्वतमक्षय परिभुजः. नमस्ते अश्वायुधाय नातताय धृष्णवे. उभाभ्यां तते नमो बाहुभ्या तव धन्वने. परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः. अतो ये इषुधिस्तु वारे अस्मन् विदेहितम्. ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय देवाय नमः. नमो हिरण्यबाहवे सेनान्येषां च पतये नमो नमो. वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो. सस्मिञ्जराय कृषिमते पदीनां पतये नमो नमो. बभ्रुषाय विव्याधिने अन्नानां पतये नमो नमो. हरिकेशाव्योपवीतिने पुष्टानां पतये नमो नमो. भवस्य हेत्ये जगतां पतये नमो नमो. रुद्राय तथाविने क्षेत्राणां पतये नमो नमो. सूताय हन्त्याय वनानां पतये
पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय भक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता औषधीनां पतये नमो नमः उच्चैघोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन अव्याधिनीनां पतये नमो नमो गगुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने इषदमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चिते असायूनां पतये नमो नमो निचेरवे परिचराय हरण्यानां पतये नमो नमः सकृप्याविव्यो जिगाव्यं मृत्सद्यो मुष्णतां पतये नमो नमः सिमध्यो नक्तञ्चरव्यापकृतानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः विषुमध्यो दन्भाविस्पष्टवो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विष्णुभ्यस्तवो नमो नमः सद्भ्यः विशुद्भ्यस्तवो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमः स्वपद्यो जाग्रद्भ्यस्तवो नमो नमः शिस्तभ्यो दावद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः अव्याधिनीभ्यो विविद्यन्तभ्यस्तवो नमो नमो उगुनाभ्यः सृंहतिभ्यस्तवो नमो नमो गृत्सेभ्यो वृत्तपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथीभ्यो रथपतिभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यः सेनानीभ्यस्तवो नमो नमः शत्रुभ्यः संग्रहीभ्यस्तवो नमो नमः स्तक्षभ्यो रथकारेभ्यस्तवो नमो नमो कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमो मृगयुग्गो शनिभ्यस्तवो नमो नमः सभ्यः सभ्यपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतिये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शततन्मने च नमो गिरिशाय च शिपिविष्टाय च नमो मीजुष्टमाय च यशुमते च नमो अश्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धन्वने च नमो अग्र्याय च प्रदम्याय च नमो आशवे चाधिराय च नमः शीघ्रियाय च सीव्याय च नमः ऊर्म्याय च वस्वन्याय च नमः सोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वद्याय च कल्याय च नमः श्लोक्याय च वस्वन्याय च नमो वन्याय च कक्षाय च नमो श्रवाय च प्रतिश्रवाय च नमो आशुचेनाय च चाशुरदाय च नमो शूराय अविन्दते च नमो वर्मिणे च वरुदिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे प्रमुषाय च नमो धूताय च प्रहिताय च नमो निषिङ्गिने चैषुमते च नमः तीक्ष्णेनवे चायुधने च नमो सायुधाय च सुगन्वने च नमः सुत्याय च प्रत्याय च नमो काट्याय च नीप्याय च नमो सोध्याय च सरस्याय च नमो नाभ्याय च वैशन्ताय च नमो कूप्याय च वर्ष्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ఇప్పుడు ఆ కొబ్బరికాయతో అభిషేకం చేయాలి. ఇట్లా కొట్టి ఆనే కొట్టి అమ్మేస్తుంది.
నువ్వు వెళ్ళి కొట్టు. ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंगाय च पशुपतिये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमः ताराय नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आलाद्याय च नमः शक्त्याय च चैन्याय च नमः सिकत्याय च प्रवाहाय च ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंगाय च पशुपतिये च नमः उग्राय च भीमाय च नमो अग्रे अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमः ताराय नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च गौरादि इवैना फलाभिषेकम् नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंगाय च पशुपतिये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमः ताराय नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम वाटर नमः हिरण्याय च प्रप्रताय च नमः किंशिलाय च चयनाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठाय च गुह्याय च नमः कल्पाय च देह्याय च नमः काट्याय च गवरेष्ठाय च नमः हृदयाय च निवेशपाय च नमः वागुंसव्याय च नमः रजस्याय च नमः शुष्काय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पग्रमणाय च अभिघ्नके नमो अक्षितते प्रक्षितते नमो वरिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिन्नकेभ्यो नमो आनीरतेभ्यो नमो आमीरतेभ्यः द्रापे अंधसस्पति दरिद्र नीललोहिता येषां पुरुषाणां येषां पशूनां मावेर्मारो मायेषां किञ्चनामवत् या ते रुद्रशिवा तनु शिवा विश्वाः वेशजी शिवा रुद्रस्य वेशजी मृडानो रुद्रो तनमयक्षततीराय तमसा विधीमते यच्चञ्चयोच्च मनुराजे पिता तदश्यामत्तव रुद्रोपनीतौ मानो महन्तं मुतमानो अर्भकं मानो उक्षितं मुतमानो उक्षितं मानो बदी पितरं मोतमातरं प्रियामानो स्तनुवो रुद्ररीर्षः मानो सौते तनयो मानो आयुष्मानो गोषुमानाश्रेषु रीर्षः वीरान् मानो रुद्रभामितो वदीद विष्मतो नमसा विधेमते आरात्ने गोग्नौ तपूर्षत्ते क्षयद्वीराय सुन्नमस्ते अस्तु रक्षा च नो अधिच देव ब्रूहा न शर्म यच्चद्विपरः स्तुयि श्रुतं दर्तसदं युवानं मृगन्न भीममुपहन्तुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः परिणो रुद्रस्य हीतिर्वृणक्तु परित्वेषय दुर्मतिरगायोः अवस्थिरामगवद्भस्तमनुष्यमीडुस्तसोक्ताय तनयाय मृडयाः मीडुस्तमशिवतमः शिवो नः शिवना भव परमे वृक्षायुधन्निदानवृत्तिं वसान आचर पिनाकं विभ्रदादहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं योतापन्नवस्तुं पङ्क्तुताः सहस्राणि सहस्रदा भावुस्तोयेतयः तासामीशाना भगवा पराचीना मुखाकृतिः सहस्राणि सहस्रशो यो रुद्रादिभूम्यां तेषागुं सहस्रयोजने अवतन्वानि तन्मसि अस्मिन् महतर्नवे अन्तरिक्षे भवादि
नीलग्रीवाशुतिकण्ठा शर्वातचमाचरा नीलग्रीवाशुतिकण्ठा दिवक्त्रं रुद्रा उपस्थिता ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिता ये भूतानामधिपतयो विशिष्टार्थपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पितुतो जनान् ये पदां परिरक्षय ऐलवुदा ये तीर्थानि प्रचरन्तु सुखावन्तो निशिङ्गिनः एतावाकस्तभूयागं सच्चदिशः रुद्रावितस्थिरे तेषां सहस्रयोजने अवदन्वानि तन्मसि नमो रुद्रेभ्यो ए पृथिव्यां ए अन्तरिक्षे ए दिवि येषामन्नं वातो वर्षमिषस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर् दशोदीचीर् दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णो यच्च नोर्वेस्ति तं भोजं मे ददामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना मृत्योर्मोक्षीयमामृता कृतैः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना मृत्योर्मोक्षीयमामृता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वशर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो నిధనపతయే నమః ఇప్పుడు అమ్మవారు కూర్చున్నట్టు అమ్మవారు అయ్యవారు కాళ్ళు గడుగుతున్నట్టు మనసులో ఊహించుకొని చేయి నిధనపతయే నమః నిధనపతాంతికాయ నమః ఊర్ధ్వాయ నమః ఊర్ధ్వలింగాయ నమః హిరణ్యాయ నమః హిరణ్యలింగాయ నమః సువర్ణాయ నమః सुवर्णलिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः शर्वाय नमः शर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः ज्वलाय नमः ज्वललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतये देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महते देवाय नमः नमो हिरण्यभाववे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः ओम नमो हिरण्यभाववे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः नमो हिरण्यभाववे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः ఇప్పుడు ఓం నమః శివాయ 11 టైమ్స్ పాడండి
नमः शिवाय। नमः शिवाय। आनंद लीजिए। नमः शिवाय।